श्रीकण्ठतनय श्रीश श्रीकर श्रीदलार्चिता। श्रीविनायक सर्वेश श्रियं वासय मे कुले। गजानन गणाधीश द्विजराज विभूषिता भजे त्वां सच्चिदानन्द ब्रह्मणां ब्रह्मणास्पते। नशाष्टवाच्यनाशाय रोगाटविकुठारिणे घृणापालितलोकाय वनानां पतये नमः। धियं प्रयच्छते तुभ्यमीप्सितार्थप्रदायिने दीप्तभूषणभूषाय दिशां च पतये नमः। पञ्चब्रह्मस्वरूपाय पञ्चपातकहारिणे पञ्चतत्त्वात्मने तुभ्यं सूनां पतये नमः। तटित्कोटिप्रतीकाश तनवे विश्वसाक्षिणे तपस्विध्यायिने तुभ्यं सेनानिभ्यश्च वो नमः। ये भजन्त्यक्षरं त्वां ते प्राप्नुवन्त्यक्षरात्मता नैकरूपाय महते मुष्णतां पतये नमः। नगजावरपुत्राय सुरराजार्चिताय च सुगुणाय नमस्तुभ्यं सुम्रडीखाय मीढुषे। महापातकसङ्घाता तमहारणभयापहा त्वदीयकृपया देव सर्वानवयजामहे। नवार्णरत्ननिगमपादसम्पुटितां स्तुतिं भक्त्या पठन्ति ये तेषां तुष्टो भव गणाधिप। श्रीकण्ठतनय श्रीश श्रीकर श्रीदलार्चिता श्रीविनायक सर्वेश श्रियं वासय मे कुले। गजानन गणाधीश द्विजराज विभूषिता भजे त्वां सच्चिदानन्द ब्रह्मणां ब्रह्मणास्पते। नशाष्टवाच्यनाशाय रोगाटविकुठारिणे घृणापालितलोकाय वनानां पतये नमः। धियं प्रयच्छते तुभ्यमीप्सितार्थप्रदायिने दीप्तभूषणभूषाय दिशां च पतये नमः। पञ्चब्रह्मस्वरूपाय पञ्चपातकहारिणे पञ्चतत्त्वात्मने तुभ्यं सूनां पतये नमः। तटित्कोटिप्रतीकाश तनवे विश्वसाक्षिणे तपस्विध्यायिने तुभ्यं सेनानिभ्यश्च वो नमः। ये भजन्त्यक्षरं त्वां ते प्राप्नुवन्त्यक्षरात्मता नैकरूपाय महते मुष्णतां पतये नमः। नगजावरपुत्राय सुरराजार्चिताय च सुगुणाय नमस्तुभ्यं सुम्रडीखाय मीढुषे। महापातकसङ्घाता तमहारणभयापहा। त्वदीयकृपया देव सर्वानवयजामहे। नवार्णरत्ननिगमपादसम्पुटितां स्तुतिं भक्त्या पठन्ति ये तेषां तुष्टो भव गणाधिप। श्रीकण्ठतनय श्रीश श्रीकर श्रीदलार्चिता श्रीविनायक सर्वेश श्रियं वासय मे कुले। गजानन गणाधीश द्विजराजविभूषिता भजे त्वां सच्चिदानन्द ब्रह्मणां ब्रह्मणास्पते। नशाष्टवाच्यनाशाय रोगाटविकुठारिणे घृणापालितलोकाय वनानां पतये नमः। धियं प्रयच्छते तुभ्यमीप्सितार्थप्रदायिने दीप्तभूषणभूषाय दिशां च पतये नमः। पञ्चब्रह्मस्वरूपाय पञ्चपातकहारिणे पञ्चतत्त्वात्मने तुभ्यं सूनां पतये नमः। तटित्कोटिप्रतीकाश तनवे विश्वसाक्षिणे तपस्विध्यायिने तुभ्यं सेनानिभ्यश्च वो नमः। ये भजन्त्यक्षरं त्वां ते प्राप्नुवन्त्यक्षरात्मता नैकरूपाय महते मुष्णतां पतये नमः। नगजावरपुत्राय सुरराजार्चिताय च सुगुणाय नमस्तुभ्यं सुम्रडीकाय मीढुषे। महापातकसङ्घाता तमहारणभयापहा। त्वदीयकृपया देव सर्वानवयजामहे। नवार्णरत्ननिगमपादसम्पुटितां स्तुतिं भक्त्या पठन्ति ये तेषां तुष्टो भव गणाधिप। श्रीकण्ठतनय श्रीश श्रीकर श्रीदलार्चिता श्रीविनायक सर्वेश श्रियं वासय मे कुले। गजानन गणाधीश द्विजराजविभूषिता भजे त्वां सच्चिदानन्द ब्रह्मणां ब्रह्मणास्पते। नशाष्टवाच्यनाशाय रोगाटविकुठारिणे घृणापालितलोकाय वनानां पतये नमः। धियं प्रयच्छते तुभ्यमीप्सितार्थप्रदायिने दीप्तभूषणभूषाय दिशां च पतये नमः। पञ्चब्रह्मस्वरूपाय पञ्चपातकहारिणे पञ्चतत्त्वात्मने तुभ्यं सूनां पतये नमः। तटित्कोटिप्रतीकाश तनवे विश्वसाक्षिणे तपस्विध्यायिने तुभ्यं सेनानिभ्यश्च वो नमः। ये भजन्त्यक्षरं त्वां ते प्राप्नुवन्त्यक्षरात्मता। नैकरूपाय महते मुष्णतां पतये नमः। नगजावरपुत्राय सुरराजार्चिताय च सुगुणाय नमस्तुभ्यं सुम्रडीकाय मीढुषे। महापातकसङ्घाता तमहारणभयापहा त्वदीयकृपया देव सर्वानवयजामहे। नवार्णरत्ननिगमपादसम्पुटितां स्तुतिं भक्त्या पठन्ति ये तेषां तुष्टो भवगणाधिप। श्रीकण्ठतनय श्रीश श्रीकर श्रीदलार्चिता श्रीविनायक सर्वेश श्रियं वासय मे कुले। गजाननगणाधीश द्विजराजविभूषिता भजे त्वां सच्चिदानन्द ब्रह्मणां ब्रह्मणास्पते। नशाष्टवाच्यनाशाय रोगाटविकुठारिणे घृणापालितलोकाय वनानां पतये नमः। धियं प्रयच्छते तुभ्यमीप्सितार्थप्रदायिने दीप्तभूषणभूषाय दिशां च पतये नमः। पञ्चब्रह्मस्वरूपाय पञ्चपातकहारिणे पञ्चतत्त्वात्मने तुभ्यं सूनां पतये नमः। तटित्कोटिप्रतीकाश तनवे विश्वसाक्षिणे तपस्विध्यायिने तुभ्यं सेनानिभ्यश्च वो नमः। ये भजन्त्यक्षरं त्वां ते प्राप्नुवन्त्यक्षरात्मता। नैकरूपाय महते मुष्णतां पतये नमः। नगजावरपुत्राय सुरराजार्चिताय च सुगुणाय नमस्तुभ्यं सुम्रडीकाय मीढुषे। महापातकसङ्घाता तमहारणभयापहा त्वदीयकृपया देव सर्वानवयजामहे। नवार्णरत्ननिगमपादसम्पुटितां स्तुतिं भक्त्या पठन्ति ये तेषां तुष्टो भवगणाधिप। श्रीकण्ठतनय श्रीश श्रीकर श्रीदलार्चिता श्रीविनायक सर्वेश श्रियं वासय मे कुले। गजाननगणाधीश द्विजराजविभूषिता भजे त्वां सच्चिदानन्द ब्रह्मणां ब्रह्मणास्पते। नशाष्टवाच्यनाशाय रोगाटविकुठारिणे घृणापालितलोकाय वनानां पतये नमः। धियं प्रयच्छते तुभ्यमीप्सितार्थप्रदायिने। दीप्तभूषणभूषाय दिशां च पतये नमः। पञ्चब्रह्मस्वरूपाय पञ्चपातकहारिणे पञ्चतत्त्वात्मने तुभ्यं सूनां पतये नमः। तटित्कोटिप्रतीकाश तनवे विश्वसाक्षिणे तपस्विध्यायिने तुभ्यं सेनानिभ्यश्च वो नमः। ये भजन्त्यक्षरं त्वां ते प्राप्नुवन्त्यक्षरात्मता नैकरूपाय महते मुष्णतां पतये नमः। नगजावरपुत्राय सुरराजार्चिताय च सुगुणाय नमस्तुभ्यं सुम्रडीखाय मीढुषे। महापातकसङ्घाता तमहारणभयापहा त्वदीयकृपया देव सर्वानवयजामहे। नवार्णरत्ननिगमपादसम्पुटितां स्तुतिं भक्त्या पठन्ति ये तेषां तुष्टो भव गणाधिप। श्रीकण्ठतनय श्रीश श्रीकर श्रीदलार्चिता श्रीविनायक सर्वेश श्रियं वासय मे कुले। गजानन गणाधीश द्विजराजविभूषिता भजे त्वां सच्चिदानन्द ब्रह्मणां ब्रह्मणास्पते। नशाष्टवाच्यनाशाय रोगाटविकुठारिणे घृणापालितलोकाय वनानां पतये नमः। धियं प्रयच्छते तुभ्यमीप्सितार्थप्रदायिने दीप्तभूषणभूषाय दिशां च पतये नमः। पञ्चब्रह्मस्वरूपाय पञ्चपातकहारिणे पञ्चतत्त्वात्मने तुभ्यं सूनां पतये नमः। तटित्कोटिप्रतीकाश तनवे विश्वसाक्षिणे तपस्विध्यायिने तुभ्यं सेनानिभ्यश्च वो नमः। ये भजन्त्यक्षरं त्वां ते प्राप्नुवन्त्यक्षरात्मता नैकरूपाय महते मुष्णतां पतये नमः। नगजावरपुत्राय सुरराजार्चिताय च सुगुणाय नमस्तुभ्यं सुम्रडीखाय मीढुषे। महापातकसङ्घाता तमहारणभयापहा त्वदीयकृपया देव सर्वानवयजामहे। नवार्णरत्ननिगमपादसम्पुटितां स्तुतिं भक्त्या पठन्ति ये तेषां तुष्टो भव गणाधिप। इति श्रीमहागणपति नवान्न वेदपादस्तवं सम्पूर्णम्।